मृत्युंजय महादेव त्राहि मां शरणागत जन्ममृत्युजराव्याधि पीडितां कर्मबन्धनै ओंकारेश्वराय नमः। श्रीअमलेश्वराय नमः। ज्योतिर्लिंगाय नमः। ॐ गणनाथ सरस्वती रविशुक्र बृहस्पतिर्पञ्चेतान् स्मरय नित्यं वेदवाणीं प्रवर्तये। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। तस्मै श्रीगुरवे नमः। ॐ मङ्गलं भगवान् शम्भो मङ्गलं वृषभध्वज मङ्गलं पार्वतीनाथ मङ्गलायस्तनो हरिः। पवित्रीकरणं ॐ पवित्रस्थो वैष्णव्यो सवितुर्वः प्रसवत्वनाम्य शूद्रेण पवित्रेण सूर्यसरश्मिभिः दशते पवित्रपदे पवित्रपूतसजद्गामः पुणे अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यः स्मरे पुण्डरीकाक्षान् समाह्याभ्यन्तरः शुचिः। पुण्डरीकाक्षः पुनातो पुण्डरीकाक्षः पुनातो पुण्डरीकाक्षः पुनातो त्रियाचमनं कुर्यात्। केशवाय नमः स्वाहा नारायणाय नमः स्वाहा माधवाय नमः स्वाहा गोविन्दाय नमः स्तौ प्रक्षाल्य। प्रणवस्य परब्रह्मर्षि परमात्मा देवता देवी गायत्री छन्दः सरस्वती सर्वेषां यामे विनियोगः। ॐ भुः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् आपो ज्योतिर्समृतं ब्रह्म भूर्भुवस्वरो। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु श्रीश्चते लक्ष्मीश्च पत्न्यां वहोरात्रे पारस्वे व्यात्तं इघ्नन्निखाणामुं मयि खाण सर्वलोकं मयि खाण त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव यमामृतः मास्तोकेतनये मानवायुखिमानो गोकुमानो वस्वे घोरेरिकः मानो वीरानुद्रभामिनो वधीरः विग्मन्तः सदमित्वा हस्ते अक्षतान् गृहीत्वा शान्तिपाठं कुर्यात्। भद्रं कर्णेव्योमानो भद्राः क्रतवो जन्तु स्वप्तो दब्धासो अपरितास उद्भिदः देवानो यथा न प्रायुवो रक्षितारो दिवे दिवे देवानां भद्रासु मतिर्जो यथा देवानागुरातिरभिनो निवर्ततां देवानागुसख्यमुपसेदि मा वयं देवाना प्रतिरन्तु जीवसे निविदा भूमहे वयं भगं मित्रमदिति वरुणगो सोममस्विना सरस्वती नः सुभगामयस्करत तन्नो वातो मयो भुवातु भेगजन्तन्माता पृथिवी तद्रावाणः सोमसुतो मयो भुवत सर्वतं दक्षिणाजमं तमीशानं धियञ्जिन्वमवसे भूमहे वयं पूषानो यथा वेदसामसद्विदे रक्षिता वायुरविद्वः स्वस्तये स्वस्ति न इन्द्रो विदस्रवाः स्वस्ति नः स्वस्तिरदारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु प्रिकदस्वामरुतः वृष्णिमातरः सुबन्धावानो विदो जगमयः अग्निजुवामनवः सूरचक्षुषो विश्वेनो देवा अवसागमन् कर्णेभिः शृणुयाम देवा भद्रं पक्षेमाक्षपजत्राः स्थिरैरङ्गैर्ष्टवागुस्तनो पर्वसे महि देवहितं जदायुः सदनिन्म शरदो हन्ति देवा चत्रानुचक्राजरसन्तनूनां पुत्रासो जतपितरो भवन्ति मानो मध्यादेरिकतार्गन्धो
अदितिर्देवोरदितिरन्तरिक्षमदितिर्माता सपिता सपुत्रः विश्वे देवादितिः पञ्चजना अदितिर्जातमदितिर्जलितमं द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेगे यतो यतः समीयसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः शान्तिर्भवतो सकलभद्रवशान्तिर्भवतो श्रीमन्महागणाधिपतये नमः इष्टदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः वाणीहिरण्यगर्भाभ्यां नमः श्रीपुरन्दराभ्यां नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः मातापितजनकमलेभ्यो नमः श्रीमद्गुरुजनकमलेभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः एतत्कर्मधानाय सांघाय सुपरिवाराय सायुधाय सुरक्षिकाय भगवते श्रीसाम्ब सदाशिवाय इन्द्रेश्वराय नमः अनन्तान्तकोटिकोटि नमस्कारं समर्पयामि प्रार्थयामि नमस्करोमि सुमुखशेखदन्तश्च कपिलो जगर्णकालम्बोदरसुविगुणो विघ्नासो विनायकगमृगेतुर्गणाध्यक्षो भालचन्द्रो द्वादशैतानि नामानि अपडे श्रियाद्भिः विद्यारम्भे बाह्ये च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्गुणेशे वा विघ्नः शशिवर्णां चतुर्भुजां प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये विसिद्ध्यार्थसिद्धिः ब्रह्मभुजो यः सुरासुरैः सर्वविघ्नहरः तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमोऽस्तुते सर्वदा सर्वकार्येषु नास्ते मङ्गलं मे साम्प्रदेशो भगवान् मङ्गलाय स्तनो हरि तदेव लग्नं शुद्धनं तदेव दाराबलं चन्द्रबलं विद्याबलं देवबलं तदेव लक्ष्मीपते दीर्घः स्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयो येषामिन्द्रस्यामूर्तयस्तु यत्र योगेश्वरः कृष्णो यत्र वातो धनुधरा तत्र श्रीविजयोर्बोधेर्वा नीतिर्मतिर्मम सर्वेष्वारम्भकार्येषु त्रेष्णे देवादिसन्तनः सिद्धिं ब्रह्मेशानुजनार्दनः विनायकं गुरुं मानो ब्रह्म विष्णु महेश्वरा सरस्वतीं प्रणम्यादो सर्वकार्यान् हेयम्बे अम्बिकं बालिके नमामयति कृष्णो ससुतसुखः सुभद्रिकां काम्बीरवासिनीं दृश्यते लक्ष्मीश्च पत्न्यां अहोरात्रे बारसे व्यात्तं मयिखाना मुम्मयिखाना सर्वलोकं मयिखाना पञ्चनद्यः सरस्वतीमपि यन्ति सद्रोदः सरस्वती तु पञ्चदासो सरितो अनन्तानन्तकोटिकोटि नमस्कारं समर्पयामि प्रार्थयामि नमस्करोमि सङ्कल्पः तिथिर्विष्णु तथा वारो नक्षत्रं विष्णुरेव च योगश्च करणं चैव सर्वं विष्णुर्मयं जगत् जजाग्रतो दूरमुदयति दैवन्तवतो सुप्तस तथैवैते दूरङ्गमं ज्योतिकां ज्योतिरेकन्दन्मे मनः शिवसङ्कल्पमस्तु सङ्कल्पसिद्धिरस्तु गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम्मायम्बेऽम्बिकं बालिके नमानयति कश्चन ससत्यसुखः सुभद्रिकां गणेशम्बिकाभ्यां नमो नमस्कारं समर्पयामि तत्वाजामि ब्रह्मणा वन्दमान सदा शास्त्रे जजमानो अहेणमानो वरुणे अवोदुर्षगो समान आयुः प्रमोखी अपां पतिवृणाय नमः ध्यायामि अक्षताणीं समर्पयामि सकलोपचारार्थे गन्धाक्षतपचपाणीं अर्पयामि गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे तुङ्गकावेरी जलेऽस्मिन् ब्रह्माण्डो जलतीर्थानि कृतमिष्ठानि तेर्वेदेन सत्येन मे देवं तीर्थं देहि दिवाकरः तस्मादुदकादुदकं गृहीत्वा पूजाद्रव्याणि सम्प्रोक्षे स्वात्मानं सम्प्रोक्षेतो आपो इष्टामयो भुवसानो वृजेत तातरामहेरणाय यजुक्षसे यो वः शिवतमो रससमाजयते अनः औषधि दिवमातरः तस्मारङ्गमाममोचित्याय निर्मद आपो जनेता चनः दीपपू
पूजनं चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुष प्राणशमुखात् भूर्भुवस्वः कर्मसाक्षिणे नमः दीपस्देवताभ्यो नमः गन्धाक्षतपुष्पाणिं समर्पयामि प्रार्थयामि नमस्करोमि शुभं करोतु कल्याणम् आरोग्यं सुखसम्पदा सुप्रबुद्धिः स्तुते महागणपति ध्यानं प्रारम्भे विनति करो गणपति विद्यादया सागरा अज्ञानस्तहरो विभूति मतदे आराध्यमोरेश्वरा चिंता क्लेश दरिद्र दुःखवदे देशान्तरा पाडवी हेरं भागणनायकं गजमुखं भक्त्या प्रभु तोस्मरे अम्बे अम्बिकं बालिके नमामि कृष्णो सततकां कामे लवासिनीं नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मस्कराय च नमः शिवाय च शिवदराय च शिवकाय नमः जजगन्धः प्रथमं जायमानोद्यासमुद्रादुतापुरीखात शेषपचाग्निशबाहो पशुतन्महि जातन्ते अर्पन्न स्कन्धाय नमः भूर्भुवस्वः महागणपते नमः स्कन्धाय नमः जगदम्बायै नमः गन्धाक्षतपुष्पाणिम् अर्पयामि लम्बोदरनमस्तोभ्यां शरणं मोदकप्रियं निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा गन्धाक्षतपुष्पाणिं समर्पयामि अम्बे अम्बिकां बालिके नमानयति कसन सशतसकः सुभद्रिकां काम्बीलवासिनीं स्कन्धाय नमः जगदम्बायै नमः गौर्यै नमः पार्वत्यै नमः गन्धाक्षतपुष्पाणिं समर्पयामि प्रार्थनापूर्वक नमस्कारं समर्पयामि श्रीनन्दीश्वराय नमः नमस्कारं समर्पयामि नमो आसुः शिशानो ऋषभो न भीमो गणः सोमशनैखणिनाम सङ्क्रन्दनो निमिषैकवीरः शतगुंसेन जयसाकमिन्द्रः नन्दीश्वराय नमः साम्ब सदाशिवाय नमः नमोऽस्तु सर्पेभ्यो जयके च पृथिवी मनो जयन्तरिक्ष जय देवतेभ्यः सर्पेभ्यो नमः नागराजाय नमः गन्धाक्षतपुष्पाणिं समर्पयामि प्रार्थयामि नमस्करोमि शिवध्यानम् ॐ वन्दे देवोमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे वन्दकभूषणं मृगधरं वन्दे वसूनां वन्दे सूर्यशाङ्कवन्दनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवां शङ्करं भूर्भुवस्वः साम्ब सदाशिवाय श्री इन्द्रेश्वराय नमः ध्यायामि अक्षतानीं समर्पयामि प्रार्थयामि नमस्करोमि पादयोः पाद्यं जामिगुं गिरिसन्नहत भगवतवसमाङ्गरददां कुर्माहि पुंसेः पुरुखं जगत् शिवेन वचसा त्वा गिरिसाक्षात् वदामसे यथा नः सर्वजगदस्मगो सुमनावसत प्रथमो देव्योऽधिकहीञ्च सर्वाञ्जं भयन् सर्वाश्च जातु धान्यो धरा चेः परासुव रथो जथाम्रो वरुणतवरुः सुमङ्गलः जय चेन गुरुद्रावितो दिक्षुजिताः सहस्रशो वेघागु सर्वाङ्गेषु स्नानीयं जलं समर्पयामि पयः स्नानम् ॐ पयः पृथिव्यां पयो कधिकुपयो दिव्यन्तरिक्षे पयोधाः वयस्वतेः प्रदिशः सन्तु मयम् पयसो रूपं जग्नवाजग्नो रूपं कर्गं धोनि सोमस्य रूपं वाजिनगो सोमस्य रूपमामिच्छा पयः स्नानं समर्पयामि शुद्धो जलस्नानम् इमं मे वरुणश्रुतेय मम ध्याचं मृडय त्वां शुद्धो जलस्नानान्तरेण दधिस्नानम् ॐ दधिक्रावणो अकारिघञ्जग्नो रससवाजिनः सुरभिनो मुखागरप्रण आयो गङ्गितारिकत साम्ब सदाशिवाय श्री इन्द्रेश्वराय नमः दधिस्नानं समर्पयामि दधिस्नानान्तरेण पुनः शुद्धो जलस्नानम् इमं वरुणश्रुतेः मध्याचमृडय शुद्धो जलस्नानान्तरेण घृतस्नानम् ॐ घृतं घृतपावानः पिबत वसां वसावानः पिबतान्तरिक्षविदसि विदसवदिशो दिव्यः स्वाहा घृतस्नानं समर्पयामि घृतस्नानान्तरेण शुद्धो जलस्नानम्
ॐ आपोहिष्टामयो भुवस्थानवरजय दधातन महेरणाय चक्षसे भूर्भुवस्वः श्रीसाम्ब सदाशिवाय श्री इन्द्रेश्वराय नमः। शुद्धोजलस्नानं समर्पयामि शुद्धोजलस्नानान्तरेण मधुस्नानम् ॐ मधुवादारितायते मधुक्षरं ते सिन्धवः माध्वेर्णः सन्त्वौखदि मधुनक्तमुतो खसो मधुमद्वार्थिपगुं रजः मधुयोरसुनः पिता मधुर्मानो वनस्पतिर्मधुमायस्तु सूर्यः माध्वेर्गावो भवन्तु नः। भूर्भुवस्वः श्रीसाम्ब सदाशिवाय श्री इन्द्रेश्वराय नमः। मधुस्नानं समर्पयामि मधुस्नानान्तरेण पुनः शुद्धोजलस्नानमाचमनीयं जलं समर्पयामि शुद्धोजलस्नानान्तरेण शर्करास्नानम् ॐ अपागुरसमद्वयसगोषोजय सन्तगुं समाहितं यपागुरसजोरसदं वो गृह्णामुतममुपयाम गृहीतोऽसीन्द्रायद्वादुषं गृह्णामे कतेजो निरीन्द्राय द्वा शर्करास्नानं समर्पयामि शर्करास्नानान्तरेण पुनः शुद्धोजलस्नानम् इमं वरुणश्रुतेऽहमध्याचमृटय शुद्धोजलस्नानं समर्पयामि शुद्धोजलस्नानान्तरेण हरिद्रादिस्नानम् ॐ जावोखदेः पूर्वाजादा देववस्त्रयुगं पुरावणेन ववृणामः गुं सत्कन्धामानि सप्त च ओखदयः समवदन्त सोमेन सह राज्ञास्मे कृणोतु ब्राह्मणस्तगुं राजन्पारयामसि। सर्वोशुद्ध्यस्नानं समर्पयामि सर्वोस्तुत्यस्नानान्तरेण शुद्धोजलस्नानं शुद्धवालः सर्वशुद्धवालो मणिवालसयास्विनाः श्येतः श्वेताक्षो कर्णाजामावलिप्ता रुद्रानभोरूपाः पार्जन्याः। शुद्धोजलस्नानं समर्पयामि शुद्धोजलस्नानान्तरेण अभिषेकार्थे गन्धोपचारैः सम्पूज्य त्वां गन्धर्वाय कनस्त्वामिन्द्र त्वां बृहस्पतिः त्वामोखदे सोमो राजा विधवानश्वादमुच्यत। सकलोपचारार्थे अभिषेकार्थे गन्धाप्तपुष्पाणिं बिल्वपत्राणिम् अर्पयामि त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं त्रिजन्मपापसंहारं दर्शनं बिल्वपत्रं च स्पर्शनं पापनाशनम् अघोरपापसंहारं बिल्वपत्रं बिल्वपत्राणिम् अर्पयामि बिल्वपत्रान्तरेण प्रार्थनापूर्वक नमस्कारं समर्पयामि। मृत्युञ्जय महादेव त्राहि मां शरणागत जन्म मृत्युजराव्याधि पीडितं नमस्कारं समर्पयामि प्रार्थयामि नमस्करोमि। अभिषेकं प्रारम्भयेत अथ न्यासं कुर्यात्। ॐ मनोजोतजोगदामाजस बृहस्पतिजग्नमिमन्तु नो दृढं जग्नघोषमिमं दधातो विजवेदवादयमादयन्तामो प्रतिष्ठ हृदयाय नमः। तपोद्यग्निः समिधा जनानां प्रतिधे नमः वायुदे मुखासं जवाय सरसे स्वाहा मुरुदानन्देवो वरदं प्रदमा वैश्वानरपदा जातमुनिं कविकुं सम्राजमतिथिं जनानामासन्नापात्रं जनयन्तु देवाः शिखायै वसुड मनमान्यते पर्वणाक्षादयामि सोमद्वा राजामृतेना नमस्तां देवामदन्तो कवचायुहं विश्वतो चतुर्थ विश्वतो मुख विश्वतो बाहो तस्वतस्वाद संबाहो व्यान्तमतिसम्परतैर्ध्यावा भूमि जनयन्ते वैकः। ॐ मानस्तोगे तनये मानायुषमानो गोकुमानो स्वेखुरेरिकः मानो वीरानुद्रभामिनो वधीरभिग्मन्तः सदमित्वा स्त्राय पट ध्याये नित्यं महेशं रचितकृणपं चारुतन्त्रावतंसां रत्नाकल्पोजलाङ्गं परशुमिकपदाभीतिहस्तं पदमासेनं समन्दा सुतुमर्गणैर्वाकृते मदानो विषवादं विषुबन्धं निकलहयनं नमः पार्वतीपतये हर हर महादेव। गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो ममाहमजानि गर्भधमात्मष्टजगन्नष्टपङ्क्त्या सह बृहदुष्ण्यः कवसो देवेः सम्यन्तु त्वादिपदा जासु त्रिपदा त्रिपदा जासकटपदाः विचन्दा जाश्चन्दाः शोचेवेः सम्यन्तु त्वा सह स्तोमाः सह सन्दसः वृतः सह प्रमादिकयः सप्तदेव्याः पूर्वे खां पन्था मनुदशधीरान्वारेभिरगत्यो नरस्मिन् च जाग्रतो दूरमुदेति देवं तदुशतश तथैवैति दूरङ्गमं ज्योतिकां ज्योतिरेकं तन्मे मनः
शिवसङ्कल्पमतो चित्रज्ञानमत चेदो धृतजोतिरन्तरमितं रजासो यस्मान्नरते कञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमतो जेनेदं भूतं भवनं चित्रज्ञानमत चेदो धृतजोतिरन्तरमितं रजासो यस्मान्नरेण कर्माण्यपसो मनीकिनो जगे गृणवन्तवितते कुधीराः यतपूर्वं चक्षमन्तः प्रजानं तन्मे मनः शिवसङ्कल्पमतो जन्म प्रज्ञानमतजयदो धृतजोतिरं तनमिदं जजासो युष्मान्नरते कञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमतो जयनेदं भूतं भुवनं भवेत्परिगृहीतं हृदयेन सर्वं मादेन जगदायते प्रहोता तन्मे मनः शिवसङ्कल्पमतो यस्मिन् दृशः सामजोगो यस्मिन् प्रतिशतार्थना वा विवाराः जभिञ्चतगुं सर्वमोतं प्रजानन् तन्मे मनः शिवसङ्कल्पमतो सुगारते सुखारतिरस्वानिव जन्ममुखाने नियतभे सुभैर्वाजनैवार्पतिष्ठं जलजीरञ्जविठं तन्मे मनः शिवसङ्कल्पमतो हरिः अम्मा सर्वादृतवादतिशतसाङ्गुलं पुरुषैवेदगुं सर्वं च भूतं च समायन्मादाकृतद्वैसानो जगन्नेनापि रोहति एतावान् स महिमातो जाया शपोरुकः त्रिपादोर्धवुदित्पुरुकः पादोष्ठेया भवद्पुनः ततो विक्रमशासनानसने अभिगतो विराटजायत विराजो अधिपूरुकः स जातो भूमिमतो पुरः त्रिमादुम्या सर्वभूतः संवृतं विगताज्यं वसुस्ताश्चले वायव्यानारण्या ग्राम्याश्च चेतमादन्या सर्वभूतरिचः रामानि जग्निरे छन्दांसि जग्निरे ध्वजायत तस्मात् अजायन्त ते केशो वयादतः गावो भजग्निरे तस्मात् जाता अजावयः तं जग्नं वदयति प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयगन्तसाध्यारिकयश्च चेतपुरुखं व्यदतुः कतिधा विकल्पयन्न मुखं किमस्यासीत् किं बाहुः किमु रूपादाहु ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरुदवैस्यः पृथिव्याकुशूद्रो अजायत चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत वायुशतानश मुखादग्निरजायत नाभ्यायासीदन्तरिक्षगुं कृष्णोर्द्युः समवर्तत पृथिव्यां भूमिदिशः सौत्रा तथा लोकान् देवा जग्नमदन्वद वसन्तोऽस्यासि राज्यं ऋग्मैद्मः शरद्दविः सतास्यासन् परिदयश्रेः सप्तसमितः कृताः देवा जग्नेन जग्नमयजन्त देवास्तानि धर्माणि व्रतमान्यासन्न देहनाकं महिमानः स्वजन्त्रजतपूर्वे साध्याः सन्ति देवा अद्भ्यः संवृतः पृथिव्यरसा च विश्वकर्मणः समवर्तदाग्रैतशतुष्टा विदधृतोपमेति तन्मतसदेव समाजानमग्रे वेदाहमेदं पुरुकं महान्तमादित्यवर्णं तमसः परस्तातो तमेव विद्वा बन्धा विदते यनाय प्रजापतिर्गर्भे अन्तर्जायमानो बहुधा विजायते तस्य जोनिं परिपश्यन्ति धीराः तस्मिन् तद्भवनान् विश्वाजो देवेभ्यः तपतिजो देवानां पुरोहितः पूर्वोजो देवेभ्यो जातो नमो रुजाय ब्राह्मये रुजं ब्राह्मं जनयन्तो देवाग्रे तद्ब्रुवन्नर्सेवं ब्राह्मणो विद्यात् स देवा असन्वते श्रीष्यते लक्ष्मीश्च पत्न्यां वहो रात्रे पारस्वेन शतानि रूपमस्मिनो व्यात्तं वैघ्नन्निघाणां सर्वलोकं वैघाणः हरिः ॐ आसुः सुसानो ऋकवो न भीमो गणागणः शोभर्षलिखनी नाम सङ्कन्दनो निमिष एकवीरः सत्त्वकोशेन अयजसाकमिन्द्रः सङ्कन्दनेन निमिषेन दिशुना दुत्कारेण दुष्टवनेन कुशुना तदिन्द्रेण जयततहद्वजुतो नर इकुहस्ते विष्णास इकुहस्ते सनिखङ्के बिर्वसि स्वगुं सुष्टासयुध इन्द्रो गणेन सगुं सृजदिष्टोमपाबाहो सुदृधन्वा प्रतिहिता परिहस्ता परिहस्पते परिदीया रथेन रक्षो आमित्रा प्रभञ्जन्सेनाः प्रमिणो जुदालयन्नस्माकमेतद्विदार्थानां बलविज्ञायस्तवीरः प्रवीरः सहस्रान्वादी सहमान उग्रः अभिवीरो
सहो जाजयितमिन्दरतमातिष्ठगोवित गोत्रविदं गोविदं वज्रभाभुञ्जयन्तमन्मप्रमिणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सकायो अनुशगुं रवध्वं अभिगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरिन्द्रः दुष्यवनः वृतनाखाडस्वस्माकुसुवेन अवतु प्रयसो इन्द्र आसान्नेता पुरयेतु सोमः देवसेनानाम् अभिभञ्जतीनां जयन्तीनां मरुतो चन्द्रब्रह्मा इन्द्रशविष्णो वरुषराज्ञा आदित्यानां मरुताकुसतो ब्रह्मा महामनसा भुवनशवानां गोपो देवानां जयतानुदस्तात् उदरिकं गवन्नायुधानं सर्वकामामनानां मनागुसे उत्रतन्वावाचिनान् वाजनाद्रुतना जयता जन्तुगोखाः अस्माकमिन्द्रः समृदय कध्वजय स्वाकञ्जा एकवसा जयन्तु अस्माकं वीराप्तले भवन्तु स्मा देवा अवदा हवे को अमेकाञ्चितं कृतलो वयन्ति गृहान्नङ्गन्नपे परहि अभिपहनदसुशोकरैधीनामित्राथमसा सचन्ताम् अवशिष्टा परापद सर्वे ब्रह्मस्वगुंसिते गच्छामि स्वामी काञ्चनोचिकः प्रेता जयता नर इन्द्रो वः शूरावः सन्तु बाहुवो नादिघ्नास यथा सद असौ जनसेनामरुतः परे कामभैतनो यथा वर्तमानाः ताङ्गुहत तमसा पर्वतेन जतामि अन्यो अन्यन्न जानन्न चतुर्बाणाः सम्पतन्ति कुमारविशिका इव तन्नेन्दु बृहस्पतिरदितिः शर्मजगतो स्वाहा सर्मजचुतो मर्मान्ते वर्मणक्षादयामिषो त्वा राजा मृतेना नमस्तां मामरोर्वरीयो वरुणते कृणोत जयन्तं त्वानुदेवा मदन्तु हरिः ॐ मा विभ्राट्यद्विपद सौम्यं मता तिम्ना प्रजाः पपोगपुरुधा विराजते उदितं जातवेदसन्देवं वहन्ति केतवः दृशविश्वाय सूर्यं मादेनापावकृतशुरा वरण्यन्तं जना अनूतं वरुणपश्यते देव्यापदयुम् मदाजनगो समञ्जातेदं प्रगणनाय देवानां मतं प्रगणना पूर्वदा विश्वते मथा ज्येष्ठरातेम्बरैरदगं सविदं मा प्रतीचीनं जनन्दो वसे ध्वनिमासुं जयन्तमनुया सुपदसे अयं वेन सम दिवीर्यन्ते चित्रं देवानामुदगादनैकं चक्षुमुदृशवरुणशाग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगो सूर्य आत्मा जगत्सुतुकश्च आन ईडाभिर्वेदते सोऽसतविश्वानरः सविता वसुतानो अभिसूर्य सर्वन्तदिन् प्रते वसे तरणिर्विश्वदशतो ज्योतिगतसूर्य स्वाभाभासिरोचनं दशोजसदेव तन्तन् संजवार जदयदयित्वहरितः सुदस्तादात्रातीवासस्तनुते स्मस्मै तन्मित्रस्य वरुणस्यापि तक्षे सूजो रूपं कृणनुतेद्यो रूपसे अनन्तमन्नद्रुतसभाजः कृष्णमन्नदवरदः संवरन्ति देव महासि वर्षोजस्रवसा ज्योतिर्दा ब्रह्म त्रायन्तैव सूर्य विश्वेदिन्द्रशपक्षत वसूनि जाते जनमानोजसा प्रतिभागं दिलिं माजादेवामुदिदासूजसनिरगुं असः प्रकृता निरपत्यातो तन्नो मित्रो वरुणो मामहन्तामदितिः नरजसा वर्तमानो निवेशयन्नमृतं मर्दं च हिरण्येन सविता रथेन देवो जाति भुवनानि पश्यन् हरिः ॐ नमस्ते रुद्रमन्यवभूतो दैकवे नमः बाहुव्यामुदते नमः जाते वृतशिवातनुरघोरा पापकाशिनी दयानसन्वा सन्तमया गिरिदन्ताभिजाकसेः जामि त्वं गिरिदन्तहसे विपुलसवे शिवान् गिरिदतां गुरुमाहि गोषेः गुरुकं जगता
शिवेन वचसात्वा गिरिसाक्षात् वदामसे यथा नः सर्वमिजगदश्मगो सुमनामसतो देवो च तद्युक्ता प्रथमो देव्यो विकगाहींच सर्वाञ्जं भयं सर्वाश्च जातु धान्यो पराशुभो जताम्रो अरुणदबभ्रुः सुमङ्गलः जय चैन गौरुदाविदो दुःश्रुताः सहस्रशो वैखा गुहैडीमहेशोजो वसपतिमीडग्रीवो विलोहितः उदैनङ्गोपादृशन्नुदः सरुषो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मे दुःखे यतो जय सजतवानो हन्तेभ्यो सैकवः परादा भगवौ वप विचन्दनुः कपर्दनो विशल्यो बाणवा उत अनयतन्नसजानिकवा पुरुषनिखङ्गतिः राते हेतिर्मेदुषमहते बभूवते धनुः परिभुज परिदे धन्वणो हेतिर्स्मानुणक्विस्पतः अदोज इकुलस्तवादे अस्मन्यते अवदत्य धनुष्वगुं सहस्राक्षसते कुदे सेजसल्यानां मुखा शिवो नः सुमना भव नमसायुधायाना तदाय तृणवे उभाभ्यां मुततै नमो बाहुभ्यां मुतमानोद्भगं मानौक्षन्दमुतमानौक्षितं मानो वदेहे पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिकः मानसो केतनये मान आयुक्यमानो गोकुमानो सदमित्वा हवामहे नमो हिरण्यवाहवे सेनान्यदिशांच पतये नमो नमो वृषभ्यो ऋगेशेभ्यः पशूनां पतये नमो नमः सत्यञ्जलाधीमते पतीनां हरिकेशायो पवीतिने पुष्णानां पतये नमो नमो बहुलसाय राजिनेनां नमो नमो भवसहत्यै जगदां पतये नमो नमः क्षेत्राणां पतये नमो नमः सूताय हन्तै वनानां पतये नमो नमो भुवन्तये वारिवस्त्रदायोगधीनां पतये नमो नमो मन्त्रिणे वाणिज्याय कक्षाणां पतये नमो नमो चेर्लोकाय कन्दयते पतीनां पतये कृष्णायुतया धावते सत्वनां पतये नमो नमः सहमानाय निव्याधिना व्याधिनीनां पतये नमो नमो निचय सेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निकन्यनैकुलिमलेस्कराणां पतये नमो नमः श्रीकायिभ्यो जिगासुसभ्यो मुष्णदां पतये नमो नमो सिमभ्यो नक्तञ्चरभ्यो वृन्दानां पतये नमः नमः अग्निगिने गिरिचराय कुलुञ्चानां पतये नमो नमः इकुमभ्यो धन्वाय विषवो नमो नमः तनवानेभ्यः प्रतिदधाने विषवो नमो नमः यशभ्यो शब्दचवो नमो नमो विसृजभ्यो वदितचवो नमो नमः स्वपभ्यो सयानेभ्यः आसीने विषवो नमो नमः तिष्ठभ्यो धावद्विषवो नमो नमः सभाभ्यः समापति विषवो नमो नमो स्वेभ्यो नमः अव्याधिनेभ्यो विवधन्तु विषवो नमो नमो गणाभितृगुमते विषवो नमो नमो गणेभ्यो गणपति विषवो नमो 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 वृषेभ्यो वृषभते विषवो नमो नमो विरूपेभ्यो विश्वरूपे विषवो नमो नमः सेनाभ्यः सेनानि विषवो नमो नमो रथेभ्यो विषवो नमो नमः शत्रुभ्यः सङ्ग्रहेत विषवो नमो नमो महद्भ्यो वर्धके विषवो नमो नमः तच्छद्भ्यो रथकारे विषवो नमो नमः कुलालेभ्यः करमारे विषवो नमो नमो निकालेभ्यः पुञ्जुषे विषवो नमो नमः सुनिभ्यो मृग विषवो नमो नमः भुभ्यः विषवो नमो नमः भवाय नमः सुपतये च नमो नीलगिरियाय श्रीकण्ठाय च नमः कपर्दिने च जगेशाय च नमः सहस्राक्षाय च धन्वने च नमो गिरिशयाय च प्रविडाय च नमो मेरुषमाय च कुमदे च नमो ऋत्वाय च वामनाय च नमो व्रियते च वरे गीयते च नमो वृद्धासबुधे च नमो ग्राय च प्रदाय च नमः सवेदाय च नमः देव्याय च श्रेभ्याय च नमो नमो नादेयाय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पर्वजाय च परजाय च नमो वधवाय च विकल्याय च नमो जगन्याय च नमः शोभ्याय च प्रसर्जाय च नमो याम्याय च धैम्याय च नमः सौख्याय च वन्याय च नमो सूर्याय च सूर्यकल्याय च नमो वन्याय च कक्षाय च नमः सर्वाय च प्रतिसर्वाय च नमः सुखेनाय च सुरथाय च नमः सूराय च भेदिने च नमो बिलमिने च कवचिने च नमो परमिने च वरुणिने च नमः सुताय च सुतसेनाय च नमो सुन्दुभ्याय
शाहनन्याय च नमो धृणवे च प्रमीसाय च नमो निखङ्गिने चैवधिमते च नमः तीक्ष्णे कवे स्वायुधिने च नमः स्वायुधाय सुत्याय च पत्याय च नमः काट्याय च निप्याय च नमः कुल्याय सरजाय च नमो नादेयाय च वैसन्ध्याय च नमः कुप्याय चावट्याय च नमो वेद्याय चातप्याय च नमो मेध्याय च वृद्याय च नमः च नमो वात्याय च रेग्नाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः साम्राय चारुणाय च नमः संगवे च पशुपतये च नमो वराय च भीमाय च नमो ग्रेवदाय च दूरे हन्त्रे च हनीयसे च नमो वृषभ्यो वरिकेशभ्यो नमस्ताराय नमः सम्भवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवदाय च नमः पाजाय च पाजाय च नमः प्रतरणाय चोत्तरणाय च नमः तीर्थाय च कुल्याय च नमः शिष्याय च वैन्याय च नमः सिकटाय च प्रवज्याय च नमः किगोसलाय च अन्याय च नमः कवर्धने च प्रथये च नमः हिरण्याय च प्रपत्याय च नमः वज्राय गोष्ठाय च नमः सल्प्याय च वेद्याय च नमो हृदयाय च निवेख्याय च नमः काट्याय च गौपरेष्ठाय च नमः सुप्याय च नमः पाकुसव्याय च रस्याय च नमः लोप्याय च लोप्याय च नमः उर्वाय च सूर्याय च नमः पर्णाय च पर्णसदाय च नमः गुरुमानाय च विगतये च नमः विगतये च प्रगितये च नमः कुर्बाधन विचभो नमो नमो वः किलिकेभ्यो देवानागुतयेभ्यो नमो विचनकेभ्यो नमांगतेभ्यो द्रापे अन्नदस्पदे दर्दनीललोहितो आसां प्रजानां मेकां वसूनां मामेर्मारो मोचनः किञ्चनाममदाय नारुद्राय तपसे कपर्दने क्षयधीराय परपरामहे मदेहे यदा स्मसतिपदे चतुर्पदे त्वरम्म जाते त्रसेवा तनोः जवाब स्वाहा वेगजे शिवा ऋतुवेगजे दयानो मृडजीवसे परिणो ऋतुसहे दुर्वणक्यवरुदे कुशधर्मतरगायोः अवस्थिरामगवतु भव परमावचायुधनदाय विदं वसनाचरपिनाकं कृतागहि विकृतविलोहित नमस्ते अस्तु भगवः जाते सहदृगुम्भे तयन्नगन्व सहदानसहद्रतो बाहुस्तवहे तयः नासामि सानो भगवः पराचीनां काकृतीयसञ्जाता सहदानजयरुदातिभूम्यां देकाकुसहस्रयोजने अस्मिन् महर्वेन्दर्शे भवादि देकाकुसहस्रयोजने वदन्मानदनमसे नीलग्रीवाहासतिकण्ठादिव गोरुद्रावसिताः देकाकुसहस्रयोजने समाचराः देहाकुसहस्रयोजने वधन्मानिधनमसे जयवृषकुस्पिञ्जरा नीलग्रीवा विलोहिताः देहाकुसहस्रयोजने वधन्मानिधनमसे जय भूतानाम् अधिपतयो विशिकासः कपर्दिनः देहाकुसहस्रयोजने वधन्मानिधनमसे जय पदां पतिलशेखरदायुधः देहाकुसहस्रयोजने वधन्मानिधनमसे जय पदां निकञ्जनः देहाकुसहस्रयोजने वधन्मानिधनमसे विदन्तराय गरुडोजनाः देहाकुसहस्रयोजने वधन्मानिधनमसे देहाकुसहस्रयोजने वधन्मानिधनमसे जय दिव्येकामर्कमिकवः तेभ्यो दश प्राजल दश दक्षिणा दश प्रतेचे दशो देचे दशोर्ध्वाः तेभ्यो नमोऽस्तु ते नो बन्तु ते नो मृडयन्तु ते जन्तिभो खाञ्जं वेदमः नमोऽस्तु रुद्रेभ्यो यन्तरिचे जय काम्बातैकवः तेभ्यो दश प्राजल दश दक्षिणा दश प्रतेचर दशो देचर दशोर्ध्वाः तेभ्यो नमोऽस्तु ते नो बन्तु ते नो मृडयन्तु ते जन्तिभो जशनो देशतमे खाञ्जं नमोऽस्तु रुद्रेभ्यो जय प्रतिमां जय कामन्नमिकवः तेभ्यो दश प्राजल दश दक्षिणा दश प्रतेचर दशो देचर दशोर्ध्वाः तेभ्यो नमोऽस्तु ते नो बन्तु ते नो देशतमे खाञ्जं भेदमः हरिः ओं वयगुं सोमव्रतेतो मनतनो गोव्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः कदे रुद्रभागः कुते वसुः अवरुद्रमतीव च देवन्त्रम्बकं यथा नो वशसस्कृतधानः श्रेयसस्कृतधानो व्यवसाययातो भेकजमस भेकजं स्वायपुरुषाय भेकजं सुखं मेघाय मेघ्ये त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं वरवारुकमिव वन्दनामृतोर्मुक्षी तौ त्र्यम्बकं जजामहे सुगन्धिं प्रतिवेदनं वरवारुकमिव
वन्दनादितो मुक्षीयमामुतः एतते विग्रहावसन्ते न परो मूजपतो यवततधन्वापि नागावसः कृतिंवादाय गुं सन्नः शिवो तेः त्रायुघञ्जमदग्नेः कश्यपश्चत्रायुघं जगदेवे पुत्रायुघं तन्नो शिवो नामा शिशुपतितीर्थपिता नमस्ते अष्टमामाहि गुंसेः निवर्तयाम्यायुघेनाध्याय प्रजननाय रायसुमोखाय सुप्रजाय नथं विधातज इमा जजान्नान्यलुक्मागमन्तरपं बभूव निहारेण प्रावृता जल्प्या चासु त्रिपौक्तशास्त्रसन्ते विश्वकर्माण्य जजनिष्ठदेव आदितगन्धर्वो अभवद्वितीयः तृतीयः पिता जनितो गदीनां पाङ्गर्भव्य ददात् पुत्रा हरिः अम्मा वरस भीमस्वधान्तध्वनि सथा स्वाहा सविग्वाचिपः स्वाहा हरिगुं हृदयनाशनिगुहृदयाग्ने कृष्णदयेन भवन् जगन्नाथ सर्वमन्तः स्नाभ्याम् ईशानमन्नुना महादेववन्तः प्रसवग्रं देवं वरिष्ठनावसुष्टोऽनुः सिंहेनिकोशाभ्यां उरन्लोहितेन मित्रगुं मरुदो भरेण साध्या भवस्कण्टकं भवस्कण्टको रुद्रशान्त्यः पार्श्वो महादेवसतशमटो वनष्टो वनपुषते पुषोपते पुरी ततः लोमभ्यः स्वाहा त्वचे स्वाहा लोहिताय स्वाहा मेदोभ्यः स्वाहा स्वाहा माङ्कुशेभ्यः स्वाहा स्नाभ्यः स्वाहा तुभ्यः मजभ्यः स्वाहा रेतसे आयवे स्वाहा आयासाय स्वाहा प्रायासाय स्वाहा संजाताय स्वाहा वियासाय स्वाहोद्यासाय शुचे स्वाहा शोचते स्वाहा शोचमानाय स्वाहा शोकाय स्वाहा तप्यते स्वाहा तपसे स्वाहा तप्यते स्वाहा तप्यमानाय स्वाहा तप्याय स्वाहा घर्माय स्वाहा नृते प्रायश्चिते स्वाहा भेगजाय स्वाहा जमाय शान्तकाय स्वाहा मृतवे स्वाहा ब्रह्मणे स्वाहा ब्रह्मत्यायै स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा दियावां पृथिवीभ्यां हरिः ॐ वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धेतिश्च मे गतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जगनेन कुलवन्तां प्राणश मे पानश मे व्यानश मे सुश मे चितं च महादितं च मे वाक् च मे मनश मे चक्षुश्च मे श्रोत्रं च मे चक्षुष मे बलं च मे जगनेन कुलवन्ताम् ओजश मे सहस्रम आत्मा च मे तनुष मे सर्वश मे कर्मश मे गानि च मे स्त्रीनि च मे परुङ्गुहि च मे शरीराणि च म आयुष्य मे जराश्च मे जगनेन कुलवन्ताम् ज्येष्ठं च म आधिपत्यं च मे मनुष्य मे भामश्च मे पश्च मे मश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वरिहिमा च मे द्राहिमा च मे वृद्धं च मे प्रदिश मे जगनेन कुलवन्तां सत्यं च मे श्रद्धा च मे जगश मे धनं च मे स्वश मे मश मे क्रीडा च मे मोदश मे जातं च मे जनिष्यमानं च मे शोकं च मे सुकृतं च मे जगनेन कुलवन्ताम् ऋतं च मे मृतं च मे स्मं च मे नामयश मे जीवातुष मे दीर्घायुं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखा च मे सुदिनं च मे जगनेन कुलवन्ताम् जन्ता च मे धर्ता च मे क्षेमश मे प्रतिश मे विश्वश मे महश मे सौमित्र मे ज्ञातं च मे सूष्य मे प्रसूष्य मे श्रीरं च मे लयश मे जगनेन कुलवन्ताम् संज मे मयश मे प्रियं च मे नुकामश मे कामश मे सोमनसश मे भगश मे द्रविणं च मे भद्रं च मे श्रेयश मे वसेयश मे त्वशश मे जगनेन कुलवन्ताम् उक्च मे शून्यता च मे पयश मे रसश मे घृतं च मे मधुश मे समिष मे सपेदिश मे कृष्टिश मे वृष्टिश मे क्षेत्रं च महोद्यं च मे जगनेन कुलवन्ताम् विरयश मे रायश मे पुष्टं च मे पुष्टिश मे विभुज मे प्रभुज मे पूर्णं च मे पूर्णतरं च मे
उयवञ्च मे क्षितञ्च मे नञ्च मे शुच मे गणेन कल्पन्ताम् वितञ्च मे भेद्यञ्च मे भूतञ्च मे भविष्य मे सुपद्यञ्च मे सुपद्यञ्च मर्दञ्च मर्दिष्य मे युक्तञ्च मे गुप्तिष्य मे मतिष्य मे सुमतिष्य मे यज्ञेन कल्पन्ताम् बृहश्च मे जवाच मे माघाच मे तिलाच मे मुद्गाच मे खल्वाच मे प्रियङ्गच मे नमच मे श्यामाकाश मे नीलाराच मे गोधूमाच मे राश्च मे जगणेन कल्पन्ताम् अस्माश्च मे वृत्तिकाच मे गलयच मे पर्वताच मे सिकताच मे वनस्पतयच मे हिरण्यञ्च मे सच मे सामञ्च मे लोहञ्च मे सीसञ्च मे द्रवुष मे अग्निशमयापच मे विरुदशमोकदयश्च मे गृष्ठपचाश्च मे गृष्ठपचाश्च मे ग्राम्याच मे बसव आरण्या च मे वितञ्च मे वित्च मे भूतञ्च मे जगणेन कल्पन्ताम् वसु च मे वसति च मे कर्म च मे शक्ति च मे धर्ष मे मश मे इत्या च मे गतिश मे जगणेन कल्पन्ताम् इन्द्रश मे सोमश म इन्द्र च मे सविता च म इन्द्र च मे सरस्वतीश म इन्द्र च मे पूखा च म इन्द्र च मे बृहस्पति च म कल्पन्ताम् मित्र च म इन्द्र च मे वरुण च म इन्द्र च मे च म इन्द्र च मे मरुत च म इन्द्र च मे विश्वे च मे देवा इन्द्र च मे जगणेन कल्पन्ताम् पृथिवी च म इन्द्र च मे अन्तरिक्ष म इन्द्र च मे द्यौ च म इन्द्र च मे नक्षत्राणि च म इन्द्र च मे दिश च म इन्द्र च मे जगणेन कल्पन्ताम् यज्ञोषु च मे रश्मि च मे धाभ्य च मे अधिपति च म उपाकुश च म इन्द्रजाम च मे मैत्रा वरुण च म अश्विन च मे प्रतिपस्थान च मे शुक्र च मे मन्थी च मे जगणेन कल्पन्ताम् आग्रयण च मे वैश्वदेव च मे ध्रुव च मे वैश्वानर च म इन्द्राण च मे महावैश्वदेव च मे मरुत्वतीया च मे निकेवल्य च मे प्रसुत च मे वाग्नेवत च मे हारियोजन च मे जगणेन कल्पन्ताम् स्पृश च मे च महसा च मे वायव्यानि च मे द्रोणकलश च मे ग्रावाण च मे दिकवणे माधवनीय च मे वैदि च मे वरहि च मे भवित च मे स्वगाकार च मे जगणेन कल्पन्ताम् अग्नि च मे घर्म च मे कच मे शूच च मे प्राण च मे स्वच मे दिति च मे दिति च मे ध्यो च मे कुलयः सुहृयो दिश च मे जगणेन कल्पन्ताम् ऋतं च म ऋतव च मे तप च मे संवत्सर च मे पूर्वष्ठीवे प्रियतधन्तरे च मे जगणेन कल्पन्ताम् एका च मे त्रिश च मे त्रिश च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे दश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदशति च म एकविंशति च मे त्रयोविंशति च मे त्रयोविंशति च मे पञ्चविंशति च मे पञ्चविंशति च मे सप्तविंशति च मे नवविंशति च मे नवविंशति च म एकत्रिंशत् च म एकत्रिंशत् च मे त्रयत्रिंशत् च मे जगणेन कल्पन्ताम् चतस्र च मे ष्ठौ च मे ष्ठौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विंशति च मे चतुर्विंशति च मे चतुर्विंशति च मे ष्ठाविंशति च मे ष्ठाविंशति च मे द्वात्रिंशत् च मे द्वात्रिंशत् च मे खट्रिंशत् च मे चत्वारिंशत् च मे चत्वारिंशत् च मे चतुश्चत्वारिंशत् च मे त्रिंशत् च मे षाचत्वारिंशत् च मे जगणेन कल्पन्ताम् द्रविश्च मे द्रवी च मे द्विवाच्च च मे द्वितीयो हि च मे पञ्चावि च मे त्रिवशत् च मे त्रिवशाच्च च मे द्रुजवाच्च मे द्रुजो हि च मे जगणेन कल्पन्ताम् वटवाच्च मे वटो हि च मौषा च मे वसा च मे ऋकवच मे वैह च मे नवाश्च मे वाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा घृतवे स्वाहा वसवे स्वाहा अर्पतये स्वाहा नेमुद्धाय उदाय वेन गोसिनाय स्वाहा विनपुंसिनान्त्यायनाय स्वाहन्त्याय भुवनाय
भुवनसपतये स्वाहा अधिपतये स्वाहा प्रजापतये स्वाहा यन्ते रामत्राय जन्दास्यमनपूर्जे त्वा पृष्ठे त्वा प्रजानां त्वा निपत्याय आयुजमेन कल्पतां प्राणोजमेन कल्पतां चक्षुजमेन कल्पतां शोकजमेन कल्पतां वाजमेन कल्पतां मनोजमेन कल्पतां आत्माजमेन कल्पतां ब्रह्मजमेन कल्पतां ज्योतिजमेन कल्पतां कुशलजमेन कल्पतां विष्णुजमेन कल्पतां जप्योजमेन कल्पतां स्तोमश्च जश्च ऋक्च सामश्च प्रेयश्च रथन्तरञ्च स्वरदेवाय गन्मावृताय भूम प्रजापतेः हरिः ॐ ऋचं वाचं प्रपद्ये मनोजजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपथे वागोजः सहोजो मयि प्राणापानो जन्म चित्रं चक्षुको हृदयशमनसो वारं निष्पतिं मे तद्यदातु सन्नो भवतु भुवनशपतिः भूर्भुवस्वः कया नक्षत्रा भुवदूते सदा वृदः सगा कया सष्टया व्रता कथा सदा हिषोमस्सदन्दसरडाजिदारुजे वसु अभिकुणसखीनां विता जयतॄणां सतं व्यास्तु ते कयास्त्वन्नमुत्याभिप्रमन्दसे त्रिव आवर इन्द्रो विससराधिपति सञ्चो असुधिपते सञ्चतुपदे सन्नो मित्रः संवरुणः सन्नो भवतु जन्मा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुग्रमः सन्नो वातः पवतागु सन्न तपतु सूर्यः सन्नः कलिकृतते देवः प्रजन्यो अभिवरेकतु वहानि सम्भवन्तु नः सुगुं रात्रिः प्रतिधीयतां सन्न इन्द्राग्ने भवतामवोभिः सन्न इन्द्रा वरुणा रातः व्यासन्न इन्द्रा पूकरा वाजसातो सुविताय संजोः सन्नो देवीरविषयापो भवन्तु पीतये संजोरविस्रवन्तु नः शोना पृथिविनो भवान् क्षणानिवेशनः सर्मसप्रताः आपोष्टामयो भवस्तानवरजे दधातन महेरणाय चिक्षसे जो वः शिवतमो रसशभाजयते देवमातरः स्मारङ्गमामवोजक्षयाय जन्मद आपो जनयथा च नः देवो शान्तिरन्तरिक्षगुं शान्तिः पृथवे शान्तिरापः शान्तिर्पृथवे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा धीरे कृगुं ममामितसमा चचुका सर्वाणि भूतानि समीक्षन्तां मामितस्याहं चचुका सर्वाणि भूतानि समीक्ष मितचुका समीक्षा कृते कृगुं ममा जोक्ते संरसजुव्या संजोक्ते संरसजुव्यासं नमसे हरसे शोचिके नमसे स्वचिके अन्यासे अस्मत्पन्तु हेतयः पावको नमस्ते अस्तुवचते नमस्ते तनक्नवे नमस्ते भगवन्नस्तु यत यतः समीयसे यतो यतः समीयसे ततो नो सन्नः गुरुप्रजाभ्यो भयन्नः पशुभ्यः सुमित्र्यान् आपो कदयः सन्तु दुर्मित्र्या तस्मै सन्तु दोष्मान् वेष्टिचञ्च वयं दिग्मः चक्षुदेवहिनं पुरस्तात् शरदः सतं जीवेम शरदः सतगुं शृणुयाम शरदः सतं ब्रह्वाम शरदः सतमदीनाः स्याम शरदः सतं भू स्वस्ति न इन्द्रो विदस्रवाः सुतिनः पूर्वावशवेदाः सुतिनदा रक्षो वरिष्ठनेमिः सुतिनो बृहस्पतिर्दधातोपयः प्रतिगाम्पयो कदीकुपयो दिव्यन्तरिक्षे पयस्वदेः प्रतितः सन्तुमयं विष्णोरराटमसि विष्णोः रुद्रेष्ठो विष्णोः शूरसि विष्णो ध्रुवो शिवैष्णवमसि विष्णुदेवता वातो देवता देवता वसवो देवता रुद्रा देवता देवता वरुदो देवता विश्वे देवा देवता बृहस्पति देवतेन्द्रो देवता वरुणो देवता सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः वै भवेनादवे भवस्वमान् भवद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमः रुद्राय नमः कालाय नमः बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वेभ्यो नमस्ते
तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा ॐ शिवो नामासित् शिवो नामास्ते पिता नमस्ते असुमामायुगुंसे निवर्तयाम्यायुगेनाद्याय प्रजननाय राय सपोखाय सुप्रजास्वाय सुविरजाय विद्वानि देव सवितदुरितानि पराशुभजतभ्रन्दन्नया शुभ शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्पृथिवे देवाः शान्तिर्ब्रह्म शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेदे सर्वे खां वा एकवेदानां गुभ्योजुष्याम सर्वे खामेन मे तद्वेदानां गुरुसेनाभिघिन् शान्तिपुष्टतुष्टिदा त्वं प्रदाभिषेकोऽस्तु वस्त्वं प्रदाभिषेकः श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं महालक्ष्मै नमः ॐ ह्रीं वर्णवर्णां हरिणीं स्वर्णरजतश्रयां चन्द्रां रणमयीं लक्ष्मीं जातवेदो मावह कामावह जातवेदो लक्ष्मीमृपगामणे अस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् असुपर्वामृतमध्याम् हस्तिनाद प्रोदने श्रियं देवीमुपपय श्रीमान् देवीजोषदां कासोस्मितां हिरण्यप्राकारां मातरां ज्वलन्ते तृप्तां तर्पयन्ते पदमस्तदां पदमोरणां तामिहोप चन्द्राप्रभासां सदा ज्वलन्तेन्द्रियं लोके देवजुष्टां दारां तां भद्रणीं तृणमां प्रपद्ये लक्ष्मीर्मेण सदां तां वृणे आदित्यवर्णे तर्षोदयातो वनस्पतिस्तपुच्छोतबिल्वः तस्य फलानि पदानुदन्तो मायान् उपैतु मां देवसखः कर्तिश्वमननाथः भ्रातुर्भूतो स्राष्टेऽस्मैन् कर्तुमिद्यं ददातु मया शुद्धमासामलां ज्येष्ठामलप्विर्णाशयाम्यां भूतिं समृद्धिं च सर्वानेव मेघ्यात् गन्धद्वारां दुरादरसां नित्यपुष्टां तामिहोपवये श्रियं मनसः काममाकोदेवं वाचः सत्यमसे महे पशूनां रूपमन्यस्य मयि श्रेः श्रतामिसः कर्तमेन प्रजाभूता मयि सम्भव श्रियं वासय मे कुले मातरं पद्ममालिने मापहर्यन्तु निर्धाने चिक्लितवसमे गृहे न च देवीं मातरं श्रियं वासय आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मा भव आद्रां यः करणीं यष्टिं सुवर्णां सूर्यां मृण्मयी लक्ष्मीं जातवेदो मा भव तामा भव जातवेदो लक्ष्मीं नृपगामिनी यस्यां हिरण्यं प्रभुतं गावो दास्योषां विन्दयं यः सुजी प्रयतोपतपाजुह्यादायं यः सुक्तं पञ्चतिसर्जं च श्रीकामः ॐ श्रीं ह्रीं श्रीं कमले कमलालय प्रसीद प्रसीद श्रीं ह्रीं श्रीं सर्वाङ्गे सुस्नानीयं जलम् अभिषेकस्नानं समर्पयामि शुद्धोजलस्नानं गंगा सिंधु सरस्वती च यमुना गोदावरी नर्मदा कावेरी सरयुर्महेन्द्रतनया शर्मणवती वेदिका क्षिप्रावित्रपति महासुरनदी कादागया गण्डकी पूर्णा पूर्णले समुद्रसहिता स्नानं सदा मङ्गलम् शुद्धोजलस्नानम् आसनं समर्पयामि शुद्धवालः सर्वशुद्धवालो मणिवालतया श्रीणाः श्वेतः श्वेताक्षो ऋणसे रुद्राय पशुपतये कर्णाजामः पार्जन्याः ॐ नमामि समीसाननिर्वाणरूपं विभुं व्यापकं ब्रह्मवेद स्वरूपं निजं निर्गुणं निर्विकल्पं निरीहं चिदाकाशमाकाशवासं भजेऽहं निराकारोङ्कारमूलं तुरीयं गिराज्ञानगोतीतमेषां गिरीशं करालं महाकालकालं कृपालं गुणागार संसारपारं नतोऽहं तुषारादिसङ्कासघोरं गम्भीरं मनोभूतकोटि प्रभाश्री शरीरं स्फुरन्मौलिकल्लोलनिचारुगङ्गा लसत्बालबालेन्दुकण्ठे भुजङ्गा चलतकुण्डलम्बोष्वनेत्रं विशालं प्रसन्नाननं नीलकण्ठं दयालं मृगाधीशजटाधरं
चरमाम्बरं मोण्डमालं प्रियं शङ्करं सर्वनाथं भजामि प्रचण्डं प्रकष्टं प्रगल्भम् अखण्डं अजं भानुकोटिप्रकाशं त्रयशूलनिर्मूलनमशूलपाणि भजेऽहं भवानीं पतिं भावगम्यां कलातीतकल्याणकल्पान्तकारी सदा सज्जदानन्ददाता पुरारी चिदानन्दसन्दोहमोहापहारी प्रसीद प्रसीद प्रभो मन्मथारी न यावतु मानाथ पादारं भजन्ति हलोकेन नराणां न तावत् सुखं शान्ति सन्तापनाशं प्रसीद प्रभो सर्वभूतान् न जानामि योगं जपं नैव पूजा न तोऽहं सदा सर्वदा सम्भूतोऽभ्यां जराजन्म दुःखो गदातप्यमानं प्रभो पाहि आपं नमामि सशम्भो प्रभो पाहि आपं नमामि सशम्भो प्रभो पाहि आपं नमामि सशम्भो रुद्राष्टकमिदं प्रोक्तं विप्रेण हरतो स्वये ये पठन्ति नरा भक्त्या तेषां शम्भो प्रसीदति शुद्धो जलस्नानं समर्पयामि मनोजोत्रजुगतां माजसबृहस्पतिर्जग्नमिमन्तनोतरिठं जग्नघोषमिमं ददातु विश्वदेवासह्यमादयन्तामों प्रतिष्ठर्ध्याय नमः बोधग्नेः बोधग्नेः समिता जनानां प्रयतु प्रतिदेनुमवायते मुखासम्माजवायो प्रभयामुजियानाः प्रवानवः शीर्षे नागमचः शीर्षे स्वाहा मूर्धारं देवो वरधिं पृथिवा वैश्वानर्मिता जातं क्लीं कपिको सम्राजमतिथिं जनानामासन्नाम् परमानिते परमणा छादयामि सोमसा राजामृतेनानुसामरोपरि यौवनसे गृणोतु यन्द्वन्द्वानुदेवामतन्तु कवचाय हों विश्वतचितुरुत विश्वतो मुखो विश्वतो शम्भाव्यां तमसि सम्पतध्यावा भूमे जनयं देव एकः निदराय उषटमास्तो केतने मानाय किमानो गोकुमानो स्वे कुरि मानो वीरानुद्रभामिनो वदीरग्मन्तः सदमित्वा हवामहे पटो वन्दे देवोमापदं सुरगुरो वन्दे जगत्कारणं वन्दे पन्नकभूषणं मृगधरा वन्दे पशूनां पदे वन्दे सूर्यसदाङ्गवन्दिनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तनाश्रयं जगदनां वन्दे शिवां शङ्करं नमः पार्वतीपतये हर हर महादेवस्त्रं सुजातो ज्योतिकासः सर्ववरोधमासदस्वः वासो अग्ने विश्वरूपकं सविभावसो देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि देवं देहि सो देहि देहि सौभाग्यवस्त्रम् अर्पयामि सौभाग्यवस्त्रान्तरेण यज्ञोपवीतं परमं पवितं प्रजापतेय सहजं पुरस्तादाय समग्रां प्रतिमोञ्जशुभ्रं यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवीतम् अर्पयामि आचमनीयं जलं समर्पयामि गन्धं विलेपयामि त्वां गन्धर्वाय खडस्त्वामिन्द्र त्वां बृहस्पतिः त्वामोक्षदे सोमो राजाय श्रीखण्डं चन्दनं दिव्यां गन्धाद्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रति गन्धम् अर्पयामि श्रीञ्चन्त्युपरि किञ्चन्ति पुंसिन्तन्ति पुनन्ति च सुरायेव प्रेमदे किन्त्वो वदति क्विन्तः गन्धम् अर्पयामि अक्षतानीम् अर्पयामि अक्षन्नमे वदन्त जवप्रियाय दूकतो तस्त्वोखत स्वभानभो विभ्रानविष्टयामति नमो
नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरोधिने च नमः श्रुताय च सुसेनाय च नमो धून्तुभ्याय च अनन्याय च त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं त्र्यन्मपापसंहारं बिल्वपत्रं शिवार्पणम् दर्शनं बिल्वपत्रं च स्पर्शनं पापनाशनम् अघोरपापसंहारं बिल्वपत्रं शिवार्पणम् बिल्वपत्राणि अर्पयामि नमो बिल्मिने च कवचिने च नमो वर्मिणे च वसुविने च महावृताय च तथैलाय च नमो धुन्दुभ्याय च अनन्याय च त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं त्रिजन्मपापसंहारं बिल्वपत्रं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतो शिवरूपाय एकबिल्वं शिवार्पणम् श्री शाम सदाशिवाय नमः पुष्पाणि समर्पयामि ॐ या ओकदिः पशुवतिः वसुवरेः अथवा एवसिध्वरेर्वेदः पारिष्णवः पुष्पाणि समर्पयामि पुष्पमालाम् चम्बकपाटलाब्जेर्पुण्या गजातिकरवीरसालपुष्पै बिलवप्रवालपुरुषेरमालदेवी संवाम्बोजयामि जगदीश्वर मे प्रसीद पुष्पं पुष्पमालाम् अर्पयामि नानापरिमलसौभाग्यद्रव्याणिम् अर्पयामि अहिदिव भोगैः प्रजयद्बाहुञ्जाय हेत्यम्बरिबाधमानः तन्नो विश्वावयुनान् विद्वान् विश्वतः नानापरिमलसौभाग्यद्रव्याणिं समर्पयामि धूपम् आग्रापयामि दीपकं दर्शयामि नैवेद्यं निवेदयामि ॐ नाभ्यायासेदन्तरिक्षकं श्रेष्ठोर्द्योः समवतदपदिव्यां भूमिदसः सौद्रादधालोकान् नैवेद्यं समर्पयामि मध्ये पानीयमुत्तरापोषाणमस्तं मुखप्रक्षालनं समर्पयामि चन्दनं चर्चयामि मुखवासाते ताम्बूलफलं समर्पयामि हिरण्मयद्रवदक्षिणामर्पयामि हिरण्यगर्भः समवतदाग्रे भूतसजातः पतिरेकयासीत सदाधार पृथिवीन्द्यामुदे मागस्मै हिरण्मयद्रवदक्षिणाम् अर्पयामि प्रार्थयामि नमस्करोमि भोलेनाथ भगवान की जय आरार्तिक्यम् आरार्तिपार्थिवगुं रजः पितरब्राहिदामभिः दिवः सदा गुंसबृहते विटतसात्म्यखं वर्तते तमः जय शिव ओंकारा बोले हर भजय ओंकारा ब्रह्मा विष्णु हरदांगे धारा हरि ओं हर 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 महादेव एकानन चतुरानन पंचानन राजे हंसासन गरुडासन वृषवाहन साजे ओं हर हर दो भुज चार चतुर्भुज दस भुजते सोहे तीनों रूप निरखता शिवजी को रूप निरखता त्रिभुवन जन्म मोहे ओम अक्षमाला वनमाला मृणमाला धारे शिवमुंडमाला धारे चंदन मृगमग चंदा केसर मृगमगले भोले शुभकारे ओम हर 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 महादेव श्वेतांबर पीतांबर बाघांबर शिवभागाम्बरयङ्गे सनकादिक ब्रह्मादिक सनकादिक रेवादिक भूतादिक संगे ओम
महादेव करके मध्य कमंडल चक्र त्रिशूलधरता शिव डमरु त्रिशूलधरता सुख करता दुख हरता जग करता जग भरता जग पालन करता ओम हर हर ब्रह्मा विष्णु सदा शिव जानतय विवेका शिव जानतय विवेका प्रणवाक्षर के ओंकारेश्वर मध्ये यह तीनों एका ओम हर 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 महादेव काशी में विश्वनाथ विराजत नंदो ब्रह्मचारे शिव योगी निधवट दर्शन पावत भुलजिक भोग लगावत महिमायति नारी ओम हर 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 महादेव त्रिगुणा स्वामी की आरती जो कोई जन गावे शिव प्रेम सहित ध्यान कहत शिवानंद स्वामी जपत हरु हर स्वामी मन वांछित फल पावे ओम हर हर देव जय शिव ओंकारा बोले हर भज ओंकारा ब्रह्मा विष्णु सदा शिव भोले भोलेनाथ हरदांगे धारा ओम हर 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 महादेव कर्पूर गौरम करुणावतारम संसार सारम सुरेन्द्रहारम सदा वसंतम भवम भवानी सहितं नमामि बृन्दारमालाङ्गुलिकालकाले कृपालमाला चतुशेखराय दिव्यं वराय च दिगम्बराय नमः शिवाय जलेन सुदलीकरणं मन्त्रपुष्पाञ्जलिं ॐ जगणेन जग्नमय जन्तदेवासानि धर्मानि प्रथमान्यासन्नः देहनाकम् त्रिपूर्वे सात्याः सन्ति देवाः राजाधिराजाय प्रसय्यसायने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै श्रवणो दधातो कुबेराय वै श्रवणाय महा ॐ स्वच्छतां राज्यं भोज्यं स्वराज्यं वैराज्यं वार्मेष्ठं राज्यं महाराजमाधिपत्यमयं समन्तपर्याये शास्त्रोमः सारवायु शान्तारदापराधा पृथिव्यै समुद्रपर्यन्ताय हे कराटते ततोऽप्यश्लोको विगतोऽमृतः परमेष्ठारमृतस्यावसन् गृहे आविष्टस्य कामप्रयविषभैर्देवासभासति धियो विषवतक्षुरुतो विश्वतो मुखो विश्वतो बाहुरुतो विश्वतस्मातो सम्बाहुभ्याम् भूमे जनयन् देवैकः मेघदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् कात्यायने च विद्महे कन्याकुमारे च धीमहि तन्नो देवी तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् रुद्रदेहाय विद्महे मेकलकन्याय धीमहि तन्नो चरणारविन्दे समन्त्रपुष्पाञ्जलिं समर्पयामि प्रदक्षिणायां प्रतिपदसि प्रतिपदेत्वानुपदसि नुपदेत्वा सम्पदसि सम्पदेत्वा प्रदक्षिणायां परिकल्पयामि प्रार्थयामि नमस्करोमि सौराष्टे सोमनाथं च श्रीशल्ये मल्लिकार्जुनामुज्जयन्यां महाङ्कालम् ओंकारम् अमलेश्वरं परल्यां वेदनाथं च डाकिन्यां सेतुबन्धे रामेशं नागेशं दारुकावणे वाराणस्यां तु विषमेशं त्र्यम्बकं गौतमीर्थे हिमालये तु केदारं कृष्णे सन्तु एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठिन्दरो सद्जन्मागतं भावस्मरणेन विनश्यति यस्य स्मृत्या च नामोक्त्या तपो यज्ञः क्रियादिशो न्यूनं सद्यो वन्दे नमच्युतमस्ते जलमादाय अनेन कृतेन रुद्राभिषेकाख्येन कर्मणा साम्ब सदाशिवः इन्द्रेश्वराय शङ्करपार्वतीभ्यां नमः प्रियतां नमः तत्सत्शिवार्पणमस्तु रुद्रार्पणमस्तु मृत्युञ्जय महादेव त्राहि मां शरणं जन्ममृत्युजराव्याधि पीडितं नमः पार्वतीपतये हर हर महादेव भोलेनाथ भगवान की जय आसने जलं निक्षिप्य ललाटे तिलकधारणं स्वः भुवः भूः हरिः ॐ जय मृत्युंजयाय रुद्राय नीलकंठाय संभवे अमृतेशाय सर्वाय महादेवाय तै नमः।